यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसति रामगीयाश्रमेषु प्रयुक्तस्स कामी नीत्वामासान् कनकवलया भ्रंशरिक्तप्रकोष्ठा आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानु वक्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श. પછી છનું છે પછી સાતનું છે મંદાગ્રાંતા છે એટલે 4 6 અને 7 તસ્ય સિદ્ધ્વા કથમપી પુરઃ કૌતુકાદાન હેતો રંતર્વાસ્વશ્ચિરમનુચરો રાજરાજસ્ય દત્યો મેઘાલોકે ભવતિ સુખિનો પ્रणयता बुद्धिचेत कंठाशेष प्रणयी जने किं पुनर्दूर संस्थे प्रत्यासन्ते नपसिदैता जीविता लंबनाति जीवोतेन स्वगुणमयि हारयिष्यन्त प्रवृत्तिं सप्रत्यग्रे कुटजकुसुमे कल्पितार्धाय तस्मै प्रीतप्रीति प्रमुखवचनं स्वागतं व्याजहार. धूमज्योतिसलिलमरुतां सन्निपातकपेदा देशार्था पटुकर विप्रापणीया जातं मंशे भुवन विदिते पुष्करा वर्तकाना